Daily. Taste the Daily. अखिलांडकोटि ब्रह्मांडनायकस्य आदि मध्यांतरहितस्य श्रियःपतेः काश्यपदगोत्रोद्भवस्य श्री कनकवल्ली सहित लक्ष्मी नृसिंहस्वामिनः देवता प्रीत्यर्थो अस्य यजमानस्य जनकुलगोत्रोद्भवस्य उत्तराषाढा नक्षत्रजातस्य मकरराशे जातस्य पवन कल्याण नामधेयस्य धर्मपत्नीसमेतस्य सह कुटुम्बस्य बान्धवस्य क्षेमस्थैर्यधैर्य विद्याभयाजनारोग्य ऐश्वर्याभिरुद्धो सर्वेषां भक्तजनानां क्षेमस्थैर्यधैर्य विद्याभयाजनारोग्य ऐश्वर्याभिरुद्धो श्री कनकवल्ली सहित लक्ष्मी नृसिंहस्वामिनः देवता प्रीत्यर्थो सम्भवद्भिर्द्रव्यैः सम्भवद्भिर्पचारैः सम्भावितानियमेन यथाशक्ति पुष्पार्चनं करिष्ये। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् वज्रनखाय विद्महे देशदृष्टाय धीमहि तन्नो नरसिंहः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्री कनकवल्ली सहित लक्ष्मी नृसिंहस्वामिदेवताभ्यो नमः। ध्यानं समर्पयामि। सहस्रवीरुडा पुरुषः सहस्राक्ष सहस्रपाद सहोमिं विश्वतो वृत्वा अत्यतिष्ठत्तशाङ्गुलम् आवाहनं समर्पयामि। पुरुष एवेदकं सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्येषाणः यदन्नेनातिरोहति आसनं समर्पयामि। एतावानस्य महिमा अदोच्चायागुष्ठपूरुषः विश्वाभूतानि त्रिपादस्यामृतम् दिवि पादयोः पाद्यम् समर्पयामि। त्रिपादोर्भवते पुरुषः पादो स्नेहा भवात् पुनः ततो विश्वम् जप्रामतु शासनानशने अपि तत्त्वयोः अर्घ्यम् समर्पयामि। तस्मात् विराटजायत विराजोऽधिपुरुषः स जातोऽत्यतिष्ठत पश्चाद्भो विमथो पुरः मुखे राजमनीयम् समर्पयामि। यत्पुरुषेण हविषा देवायज्ञमसन्मत वसन्तोऽस्यासीराज्यम् ग्रीष्मयध्मः शरद्धभिः शुद्धोदकस्नानम् समर्पयामि। सप्ताक्षरसन्परिधयः सप्तसमिधः कृताः देवायज्ञम् तन्मानाः अवघ्नन् पुरुषम् पशुम्। श्री कनकवल्ली सहित लक्ष्मी नृसिंहस्वामिदेवताभ्यो नमः। वस्त्रम् समर्पयामि। तञ्यज्ञम् बर्हिः प्रोक्षन् पुरुषम् जातवकृतः येन देवायजन्त साध्यार्षयश्रये उपवेदम् समर्पयामि। तस्मात् यज्ञात् सर्वभूतः सम्भृतम् मृगराज्यम् पशुगुस्ताविश्चक्रेवायव्यानो आरण्यान् ग्राम्याश्रये दिव्यश्री सन्दनम् समर्पयामि। ओम् केशवाय नमः। ओम् नारायणाय नमः। ओम् माधवाय नमः। ओम् गोविन्दाय नमः। ओम् विष्णवे नमः। ओम् मधुसूदनाय नमः। ओम् त्रिविक्रमाय नमः। वामनाय नमः। ओम् श्रीधराय नमः। ओम् ऋषिकेशाय नमः। ओम् पद्मनाभाय नमः। ओम् दामोदराय नमः। ओम् सङ्कर्षणाय नमः। ओम् वासुदेवाय नमः। ओम् प्रद्युम्नाय नमः। ओम् अनिरुद्धाय नमः। ओम् पुरुषोत्तमाय नमः। ओम् मदोक्षयाय नमः। ओम् नारसिंहाय नमः। ओम् अच्युताय नमः। ओम् जनार्दनाय नमः। ओम् उपेन्द्राय नमः। ओम् हरये नमः। ओम् श्रीकृष्णाय नमः। ओम् श्रीकृष्णवरब्रह्मणे नमः। सवाय देवाय नमः। ओम् सर्वाय देवाय नमः। ओम् ईशानाय देवाय नमः। ओम् पशुपतये देवाय नमः। ओम् रुद्राय देवाय नमः। ओम् उग्राय देवाय नमः। ओम् भीमाय देवाय नमः। ओम् महतो देवाय नमः। ओम् कनकवल्ली सहित लक्ष्मी नृसिंहस्वामिदेवताभ्यो नमः। नानाविधपरिमलपत्र पुष्पाक्षरपूजनम् अखिलाण्डकोटि ब्रह्माण्डनायकस्य आदिमध्यान्तरहितस्य
దేవతా ప్రీత్యర్థో అస్య యజమానస్య జనకుల గోత్రోద్భవస్య ఉత్తరాషాఢ నక్షత్ర జాతస్య మకర రాశి జాతస్య పవన్ కళ్యాణ్ నామధేయస్య ధర్మపత్ని సమేతస్య సహ కుటుంబస్య బాంధవస్య క్షేమత్తై శాండీ సైడ్ अस्मिन् वर्तमानस्य महार्गचान्द्रमानेन श्रीकृष्णावसनाम संवत्सरे दक्षिणायने हिमवन्तऋतौ मार्गशिरमासे शुक्लपक्षे चतुर्थ्याम् इन्दुवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुण विशेषणविशिष्टायाम् शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य आदिमध्यान्तरहित जातस्य पवन कल्याण नामधेयस्य धर्मपत्नी समेतस्य सह कुटुम्बस्य देवता प्रीत्यर्थो अस्य यजमानस्य जनकुल गोत्रोद्भवस्य उत्तराषाढ नक्षत्र जातस्य मकर राशि जातस्य पवन कल्याण नामधेयस्य धर्मपत्नी समेतस्य सह कुटुम्बस्य बान्धवस्य क्षेमस्थैर्यधैर्य विद्याभयाजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थो सर्वेषाम् भक्तजनानाम् क्षेमस्थैर्यधैर्य विजयभयाजनारोग्य ऐश्वर्याभिवृद्ध्यर्थो श्रीकनकवल्ली सहित लक्ष्मी ऋतुमस्वामिनः देवता प्रीत्यर्थो सम्भवद्भिर्द्रव्यैः सम्भवद्भिरुपचारैः सम्भाविता नियमेन यथाशक्ति पुष्पार्चनम्